स्तमनचरणं कुर्मः। विश्वानि देव सवितर्दुरितानि परासु वा यद्भद्रं तन्न आसु वा वाक्य वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। नमः पाणिनिकात्यायन पतञ्जलिभ्यः शब्दविद्यासम्प्रदायकर्तृभ्यो नमः ऋषिभ्यो मुनिभ्यो गुरुभ्यश्च नमो नमः। नमः सर्वेभ्यः भवद्भ्यः श्रोतृभ्यः। अस्माभिः गते पाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र पूर्वकृदन्तप्रकरणं पठन्तः स्मः। प्रकरणस्य अस्य अस्माकं क्रमे तत्र ऊनपञ्चाशः पाठः अथवा नवचत्वारिंशः पाठः गतपाठः प्रवृत्तः आसीत्। तत्र क्षणमेकम्। हम्म, पतिंवरा कन्या इति उदाहरणं कुत्र अस्ति? सहितविदमः विश्वम्भरा रथन्तरं साम एतत्तु विगतः इतः आरभ्य नाम संज्ञायां भर्तृवृजिधारिसहितविदमः इत्यस्य सूत्रस्य पतिंवरा कन्या इति उदाहरणात् आरभ्य अस्माभिः पठितं। तत्र पति इति उपपदे वृ धातोः एषः खच् प्रत्ययान्तः प्रयोगः अथवा उदाहरणम् अस्माभिः दृष्टमासीत्। ततः शत्रुञ्जयः हस्ती इति साधितं, युगन्धरः पर्वतः इति साधितं, शत्रुन् सहते इति शत्रुन् सहः इति साधितं, शत्रुन् तत्र तपति इति शत्रुन् तपः, अरीं दमति इति अरिन्दमः, शमनार्थकः एषः भवति, सकर्मकः भवति। मतान्तरे तु तत्र अन्तर्भावितृण्यर्थः अत्र उच्यते इति उक्तम्। तदनन्तरं गमश्च इति सूत्रम् अस्माभिः पठितं। सुबन्ते कर्मण्युपपदे गम धातोः खच् इति प्रत्ययः भवति संज्ञायां गम्यमानायां। संज्ञायां भृतृ इत्यादि सूत्रतः संज्ञायाम् इति अनुवर्तते। अतः एवं तत्र एतावान् विषयः गते पाठे अस्माभिः पठितः आसीत्। ऊनचत्वारिंशः एषः पाठः तत्र एषः प्रवृत्तः आसीत्। इदानीम् अस्माकं क्रमे पञ्चाशः पाठः आरब्धः भवति अथवा पञ्चाशत्तमः पाठः पूर्वकृदन्तप्रकरणस्य आरब्धः भवति। तत्र अग्रिमं सूत्रम् अधुना अस्माभिः पठनीयं वर्तते। अग्रिमं सूत्रं वर्तते अन्तात्यन्ताद्धदूरपारसर्वानन्तेषु डः इति। अस्य सूत्रस्य पदच्छेदं पश्यामः।
अन्तात्यन्ताद्धतूरपार सर्वानन्तेषु इति सप्तमी विभक्तेः बहुवचनान्तम् अस्ति। सप्तम्यन्तम् अस्ति इति कारणतः उपपदमतिङ् इत्यनेन क्षन्तव्यः। तत्रोपपदं सप्तमी स्थमित्यनेन उ- उपपदानि एतानि सर्वाणि अत्र अपेक्षितानि सन्ति। एकक्षणम्। डः इति प्रथमान्तं भवति। विग्रहः कथम्? अन्तश्च अत्यन्तश्च। अत्र पश्य, अन्तश्च अत्यन्तश्च अध्वा च। अध्वन् शब्दः भवति। अध्वा अध्वानौ अध्वानः एवं तत्र रूपाणि भवन्ति। आ, ततः आम्, किमुक्तं मया? अन्तश्च अत्यन्तश्च अध्वा च दूरं च। दूरं च पारं च सर्वश्च अनन्तश्च। अन्तात्यन्ताध्वदूरपारः सर्वानन्ताः तेषु। अन्तात्यन्ताध्वदूरपार सर्वानन्तेषु एवम् अत्र इतरेतरयोगद्वन्द्वः अवगन्तव्यः। ततः अत्र धातोः प्रत्ययः परश्च इति अधिकारत्रयम् कर्मण्यण् इत्यतः कर्मणि सुपिस्थः इत्यतः सुपि इति अनुवर्तते। सूत्रस्य अर्थः अस्माभिः द्रष्टव्यः। तत्र अ, संज्ञायामिति निवृत्तम् इति कथयति। तद्व्याख्यानेन अथवा अस्वरितत्वात् निवृत्तिः भवति। नाम स्वरितेन अधिकारः, नाम स्वरितेन चिह्नेन अनुवृत्तिः इति भवति खलु। अतः तस्य अनुवृत्तिः इतः पूर्वं सूत्रेषु विद्यं पूर्वं नाम गमश्च इत्यत्र एव संज्ञायाम् इति आगतम्। कुतः? अस्मात् सूत्रात्, संज्ञायां भृघृ इति सूत्रात्। पुनः अत्र तु संज्ञायाम् इत्यस्य सम्बन्धः नास्ति। लक्ष्यानुरोधेन तथा निर्णीयते, व्याख्यानेन च सः अर्थः सम्पाद्यते। ततः सूत्रार्थं कथयति, एषु गमेर्डः स्यात्। नाम एतानि तत्र कर्मरूपाणि उपपदानि यदा भवन्ति तदा गम् धातोः डप् प्रत्ययः भवति इति। समीचीनम्। ततः आ, तत्र रूपं साधनीयम् अस्ति। हा, गमश्च इत्यतः गमः इति अपि अनुवर्तते खलु, सत्यं। तन्न मया उक्तं, तदपि अवधानं कुर्वन्तु। एतद् गतसूत्रं यदस्ति ततः गमः इति पञ्चम्यन्ततया अनुवर्तते। अतः एव गमेः डः स्यात्। गमेः इति इक् प्रत्ययेन निर्देशः अस्ति, नाम गम् धातोः इति अर्थः। गम्लु धातुः लिदित् अस्ति, तच्च गत्यर्थकः, स च गत्यर्थकः। उदाहरणं साधनीयं। प्रथमं पश्यामः। अन्तं गच्छति इति अन्तगः इत्यादि इत्यादि शब्देन अन्यानि उदाहरणानि अस्माभिः स्वयं साधनीयानि। एकम् उदाहरणं साधयित्वा ग्रन्थकारः अत्र प्रस्तुतवान्। अन्तं गच्छति, तत्र नाम अन्तिमः यः भागविशेषः कस्यचिदपि वस्तुनः, मार्गस्य वा पुस्तकस्य वा अध्ययनस्य वा कक्षायाः वा पाठ्यक्रमस्य वा यत्किमपि अन्तं गच्छति, सः अन्त्यगः भवति। तर्हि अन्तम् इति कर्मणि उपपदे गम् धातोः ड प्रत्ययः भवति। ड इत्यत्र डकारस्य चुटु इत्यनेन इत संज्ञा भवति, अ इति अवशिष्यते। अन्त गम्
अ अन्त अं ग गम अन्त अं गम अ इति स्थितिः जायते। ततः अन्तं आम् अन्त अम् इत्यत्र सुपो धातु प्रातिपदिकयोः इत्यनेन अम् इत्यस्य लोपः भवति। अन्त गम अ। इदानीम् अत्र नाम अन्त गम एवं स्थितिः अस्ति खलु। पश्यन्तु तत्र गम अपि च अ, एषः अ ड प्रत्ययस्य अवशिष्टः अस्ति। अत्र किञ्चित् अवधानं कुर्मः। एकं सूत्रमस्ति टेः। तेन सूत्रेण उच्यते यत् डित् प्रत्ययः यदा परतः भवति तदा टेः लोपः भवति, परन्तु सः टिः भ संज्ञकस्य स्यात्। तर्हि गम् अ इति स्थिते गम् नाम डित् प्रत्ययः ड अस्ति यस्य अ अवशिष्टः सम्यक्। गम् इत्यत्र टि भागः अपि अस्ति अम् इति सम्यक्। परन्तु टेः इति सूत्रस्य कृते भसंज्ञा या अपेक्षिता सा भसंज्ञा गम् इत्येतस्य नास्ति। नास्ति तर्हि टेः इत्यनेन गम् इत्यत्र अम् इति टेः लोपः कर्तुं न शक्यते। स च अपेक्षितः। यथा अम् इत्यस्य लोपः भवति तदा किम् अवशिष्यते ग। ग अ ग मेलनेन अन्त ग इति रूपं साधनीयमस्ति। परन्तु टिलोपः टेः इति सूत्रेण न प्राप्यते। किमर्थं न प्राप्यते? यतोहि गम् इत्यत्र यः अम् इति भागः अस्ति सः तस्य भसंज्ञा नास्ति। इदानीं भसंज्ञा कस्य भवति इति सन्धिप्रकरणे तत्र पठ्यते यचिभम् इति सूत्रेण। तेन उच्यते यकारादिः अथवा अजादिः प्रत्ययः परतः भवति। अजादिप्रत्ययः अत्र अस्ति ड। यदा परतः भवति तदा पूर्वस्य भसंज्ञा भवति, परन्तु सः यकारादिः अजादिः वा स्वादिप्रत्ययः स्यात्। अत्रैव समस्या अस्ति। एषः ड प्रत्ययः स्वादिप्रत्ययः नास्ति। एषः ड प्रत्ययः तु तृतीयाध्याये अस्ति। अत्र पश्यन्तु, तृतीयाध्यायस्य द्वितीयपादस्य 48 एतत् सूत्रं भवति। स्वादयः तु कुतः आरभ्यन्ते? चतुर्थाध्यायस्य प्रथमे पादे सूत्रं भवति स्वौजस्मौढषष्ठाभ्यां बिस् इत्यादि। ततः पञ्चमाध्यायस्य उरः प्रभृतिभ्यः कप् इति कप् प्रत्ययः यत्र उक्तः वर्तते तावत् पर्यन्तं तत्र ये प्रत्ययाः उक्ताः सन्ति ते प्रत्ययाः स्वादयः प्रत्ययाः भवन्ति। अतः अ, तेषु एषः डप् प्रत्ययः नान्तर्भवति। नाम अजादिः अस्ति परन्तु स्वादिः नास्ति। स्वादिः नास्ति इति कारणात् गम् इत्येतस्य भसंज्ञा अपि न भवति। भसंज्ञा न भवति, अतः कारणादेव टेः इति सूत्रम् अत्र न प्रवर्तते। तर्हि यदि टेः इति सूत्रम् अत्र न प्रवर्तेत अम् इति टिभागस्य लोपार्थं, तर्हि ड प्रत्ययस्य नाम अन्तात्यन्तात् दूरपार सर्वानन्ते षुडः इत्यनेन यः डप् प्रत्ययः कृतः तस्य डित् करणस्य किं प्रयोजनमस्ति? व्यर्थं खलु। तत्र डकारः अनुबन्धः किमर्थं योजनीयः? व्यर्थं खलु। हा, अतः एव तत्र उच्यते यत् डित् करणम् अत्र व्यर्थं सत् कञ्चन विशिष्टं सिद्धान्तं ज्ञापयति। सः कः सिद्धान्तः तत्र कथयति भट्टोजीदीक्षितमहोदयः? डित्तु सामर्थ्यात् अभस्यापि टेर्लोपः। नाम डित्करणं यत् कृतमस्ति तत् सामर्थ्यात् ज्ञायते यत् यस्य भसंज्ञा नास्ति गम् इत्यादिकस्य
तस्यापि टेः लोपः भवति, अन्यथा डित्करणं किमर्थं, डित्करणं व्यर्थं भवति। अतः वस्तुतः ड इति प्रत्यये डकारः यः इत् कृतः, तेन यः सिद्धान्तः बहिरागतः, यद् डित्तुसामर्थ्यात् टेः इत्यनेन यद्यपि भसंज्ञकस्य एव तत्र टेः लोपः क्रियते, परन्तु क्वचित् भसंज्ञा यदि नास्ति तदापि टेः लोपः सम्भवति इति। एवं सिद्धान्तेन गम् इत्यत्र विद्यमानस्य अम् इत्यस्य लोपः क्रियते। एतादृशी चर्चा अथवा एतद् वाक्यं समानमेव कदाचित् भवद्भिः तिङन्तप्रकरणे तत्र लुट्लकारस्य साधनसमये भविता इति रूपं यदा साधयामः तदा तत्र भूधातोः लुट् लुटः तिप् शपं प्रबाध्य तास् विकरणप्रत्ययः भवति। भू तास् तिप् धातोः तत्र तासः ईडागमः, धातोः गुणः अवादेशः, भव ई तास् तिप् लुटः प्रथमस्य डारुरस इत्यनेन तिपः स्थाने डा आदेशः भवति, डा इत्यस्य आ इति अवशिष्यते। तर्हि तत्र अपि एषा एव स्थितिः भवति। तिपः स्थाने डा इति कृतः आदेशः स्वादिप्रत्ययः नास्ति। स्वादिप्रत्ययः नास्ति इति कारणतः तत्र भसंज्ञा तास् इत्यस्य न भवति इत्यतः टिलोपः न प्राप्तः भवति टेः इत्यनेन। अतः तत्रापि एषा पङ्क्तिः अयं च सिद्धान्तः समानरीत्या उच्यते यत् डित्तुसामर्थ्यात् अभस्यापि टेः लोपः भवति, अन्यथा तत्र लुटः प्रथमस्य डारौरस इत्यत्र डा इति एतस्य आदेशस्य डित्करणं व्यर्थं स्यात्। समानः एव विचारः अत्रापि अस्ति। यदि तत्रत्यः विचारः श्रुतः अस्ति तर्हि अत्र अवगमने क्लेशः न स्यात्। यदि तत्रत्यः विचारः नापि श्रुतः तथापि मया विस्तरेण अत्र बोधयितुं मम पक्षात् यत्नः कृतः। तथापि अस्मिन् विषये कश्चन संशयः प्रश्नो वा स्यात् तर्हि अवश्यं पृच्छन्तु। अन्तं गच्छति इत्यत्र अन्तगः इति उदाहरणमेवं साधयन्तु च। अवगतं वा मान्यः? अवगतं महोदय। अस्तु महोदय, धन्यवादः। अग्रे उक्तम् इत्यादि अर्थात् सूत्रे अन्यानि यानि उपपदानि, एकक्षणं मान्यः, एकक्षणं। जी जी। न श्रूयते आचार्य। महोदय एकक्षणम्। अस्तु अस्तु अस्तु।
अस्तु मान्यः। आम्, श्रूयते खलु? आं अधुना श्रूयते महोदय, श्रूयते महोदय। आं श्रूयते आचार्य। क्षन्तव्य, मध्ये काचित् दूरवाणी आगता, अतः व्यवधानं जातम्। अस्तु, ततः हा, अन्तग इत्यादि अन्यानि रूपाणि, यथा अत्यन्तं गच्छति इति अत्यन्तगः इति उदाहरणं भविष्यति। अध्वानं गच्छति इत्यत्र अध्वगः इति उदाहरणं भविष्यति। अत्र अध्वन् इति शब्दः भविष्यति, तत्र न लोपः प्रातिपदिकान्तस्य इत्यनेन नकारस्य लोपः भविष्यति, अध्वगः इति रूपं सेत्स्यति। तथा दूरं गच्छति इति दूरगः, पारं गच्छति इति पारगः, सर्वं गच्छति इति सर्वगः, अनन्तं गच्छति इति अनन्तगः। एवम् एवम् अन्यानि अपि उदाहरणानि अत्र अस्माभिः ज्ञातव्यानि भवन्ति। मन्ये एतानि उदाहरणानि स्पष्टानि स्युः। कश्चन प्रश्नश्चेत् प्रष्टुं शक्नुमः, अन्यथा वयम् अग्रे वार्तिकं पश्यामः। स्पष्टमस्ति महोदय। अस्तु महोदय, धन्यवादः। सर्वत्र पन्नयोरुपसङ्ख्यानम् इति अस्ति एकं वार्तिकम्। एतत् किं कथयति? नाम यानि उपपदानि सूत्रे पठितानि खलु, कति सन्ति एतानि? एतानि सन्ति अन्त, अत्यन्त, अध्वन्, दूर, पार, सर्व, अनन्त, सप्त सन्ति। तर्हि एषु उपपदेषु तत्र उपपदद्वयम् इतोपि योजनीयम्। एकं सर्वत्र, अपरं पन्न। नाम सर्वत्र इति उपपदे सति अपि गम् धातोः डप् प्रत्ययः, पन्न इति उपपदे सत्यपि गम् धातोः डप् प्रत्ययः वक्तव्यः इति भावः। अतः तत्र उदाहरणं साध्यते सर्वत्र गः इति। सर्वत्र गच्छति इति सर्वत्र गः अन्या प्रक्रिया पूर्वदेव भवति। तत्र पन्न उपपदे वदति पन्नम्। अग्रे पश्यामः, क्षणमेकम्। पन्नम् अर्थात् पतितम्। पन्नम् इत्यस्य को अर्थः? पतितम्। गच्छति इति पन्नगः। पन्नम् इति पद्यतेः नाम पदगतौ इति धातुः अस्ति, तस्मात् क्त प्रत्ययं कुर्मः। पद क्त, क्त एतस्य त अवशिष्यते। पद त इति स्थिते रदाभ्यां निष्ठातो नः पूर्वस्य च दः इत्यनेन धातोः दकारस्य निष्ठा तकारस्य च नकारादेशः भवति। प न न पन्न इति सिद्धं भवति। पन्नम् इति पद्यतेः कृतान्तं क्रियाविशेषणं च भवति इति उक्तम्। तर्हि पतितं गच्छति अर्थ पन्नम् अर्थात् पतितं नाम पतित्वा गच्छति, सः पन्नगः भवति। सर्पः इत्यादिः तत्र अर्थः भवति। सर्पः पतित्वा गच्छति कथं भवति महोदय? तत्र पतनेन एषः अभिप्रायः अस्ति यत् अधोमुखः सन्, नाम एवं सर्पणं कृत्वा एवमेवमेवमेवं गच्छति यः, सः पन्नगः भवति। अतः सर्पार्थे एषः प्रयोगः प्रयुज्यते। तत्र पतनम् एतस्य सर्वात्मना एषः एव अर्थः न, यत् उपरिष्टात् कुतश्चित् पतति आदौ तदनन्तरं गच्छति इति न। नाम पतितः सन् नाम अधः भूमौ सर्वात्मना स्वशरीरस्य स्पर्शं कुर्वन् गच्छति, तथा रीत्या सा क्रिया अत्र पतनशब्देन अथवा पन्नशब्देन विवक्षिता वर्तते, पदगतौ इति। अतः पन्न तत्र पन्नं गच्छति इति
पन्नगः। पन्नं नाम पतितं नाम, एवं रीत्या अत्र अर्थसङ्गतिः करणीया भवति। अस्तु महोदय। नाम सः कदापि न उत्तिष्ठति, सर्वदा पतनावस्था यथा भवति, अस्माकम् अधो मुखता यथा भवति तद्वदेव गच्छति सर्वदा। सर्पः कदापि यथा वयम् उत्तिष्ठामः तथा उत्तिष्ठति वा? उत्तिष्ठति, परन्तु तस्मिन् समये प्रायः चलनं न्यूनं करोति यदा फणिं विस्तारयति। सामान्यतया सः अधः एव पतनावस्थायामेव गच्छन् भवति, अतः अत्र एवं सङ्गतिः क्रियते मन्यः। आचार्य, आम् एकः प्रश्नः अस्ति। आम् आम् आम्। सर्वत्र अन्धकः, पन्नगः, दूरगः, यत् सर्वं संज्ञा खलु? न न, संज्ञा नास्ति। सूत्रे संज्ञा नास्ति। एषा संज्ञा भवितुमर्हति पन्नगः, परन्तु सूत्रे संज्ञा नास्ति। वस्तुतः एषापि संज्ञा तथा नास्ति, विशेषणमेव अत्र स्वीकर्तुं शक्नुमः। सर्पार्थे संज्ञात्वेन दृश्यते, परन्तु पतितं यः कोऽपि गच्छेत् सः पन्नगः भवितुम् अर्हति। यथा गोधा भवति, गोधा अपि एवमेव गच्छति, तो गोधा अपि पन्नगा भवितुम् अर्हति। गृहगोधिका पन्नगः संज्ञा खलु? हाँ, वस्तुतः सर्पार्थे पतित्वा गच्छति सः पन्नगः। हाँ, यदा पतितं। वयं वदामः पन्नगः, स संज्ञा भवति खलु? हाँ, संज्ञा अपि भवितुम् अर्हति, परन्तु सर्वात्मना एषा संज्ञाशब्दः एव इति नास्ति। अन्येऽपि पन्नगः हाँ, भवितुमर्हति यथा वा तत्र? उदाहरणाय सेनायां युद्धं करोति कश्चन सैनिकः, तस्य पादे केनापि प्रहारः कृतः, गोलिका लग्ना, ततः सः पतित्वा गच्छति। अथवा क्वचित् तैः शत्रुः यथा न जानीयात् एषः समीपम् आगच्छन् अस्ति इति कारणतः सर्पवत् अधः पतनं कृत्वा गन्तव्यं भवति। अतः तदा चेत् तेऽपि पन्नगाः भवन्ति। परन्तु तदपि सत्यं यत् एषा काचित् संज्ञा अपि अस्ति सर्पादीनां प्राणिनां, पन्नगभूषणं मृगधरम् इत्यादि। तत्र पन्नगभूषणः शिवः भवति, तत्र नाम सर्पः एव यस्य भूषणम् अस्ति। अतः सर्पार्थे एषा संज्ञा अपि अस्ति, परन्तु संज्ञा इतर अर्थे अथवा संज्ञातः भिन्नार्थे अपि एषः शब्दः प्रयोक्तुं शक्यते इति उभयथापि अत्र विवेकः करणीयः महोदय। अस्तु आचार्य। किमर्थम् अहं पृष्टवान्? हम्म। संज्ञायां निवृत्तम् इति आरम्भे दत्तं। अतएव अतएव तदर्थं अतएव अतएव तत्र प्रकृते वार्तिके तत् नाम निवृत्तिः वार्तिके अपि सम्भवति, सम्बध्यते। संज्ञायाम् इत्यस्य निवृत्तिः सूत्रार्थं या उक्ता, सा निवृत्तिः वार्तिके अपि सम्भवत्येव, जायते एव। अतः कारणात् प्रकृते पन्नगः इति संज्ञायामपि सिद्ध्यति, असंज्ञायामपि सिद्ध्यति। संज्ञायाम् एव सिद्ध्यति इत्यपि नास्ति विषयः। एवं रीत्या अत्र विवेकः करणीयः। अस्तु अस्तु आचार्य। अत्र एतादृशः कोऽपि विशेषः अस्ति चेत् व्याख्यायामपि द्रष्टुं शक्नुमः एकक्षणम्। सर्वत्र सर्वत्र शब्दे पन्नशब्दे चोपपदे गमेर्डस्योपसङ्ख्यानमित्यर्थः। आम्, एतेनापि कोऽपि विशेषः नोक्तः। नोक्तः चेत् तर्हि अस्माभिः एवमेव अत्र विवेकः करणीयः। यतः संज्ञायाम् इति तु निवृत्तिः कृता अस्ति। यत्र विशेषेण संज्ञायामेव प्रत्ययः अपेक्षितः तत्र तु उच्यते एव साक्षात्। यतः इमाः संज्ञाः न सन्ति खलु, अन्तगः, अत्यन्तगः, दूरगः इत्यादि। एवमेव पन्नगः इत्यपि संज्ञा भिन्नार्थे अपि प्रयोगः भवितुम् अर्हति। संयोगवशात् काचित् संज्ञा तत्र जायमाना अस्ति तर्हि सम्यक्। पन्नगः सर्पार्थे यदि संज्ञा अस्ति तर्हि तदर्थमपि सः शब्दः सिद्धः भवितुम् अर्हति खलु। एवं विवेकः अत्र करणीयः भवति।
महोदय, आम्। समाप्तं वा? तत् शङ्का समाप्तं वा? समाप्ता वा? आ, न लक्ष्मणं न महोदयः एव वदेत्। आम् आम् आचार्य। वदतु, अस्- भवती वदतु। तत्र पन्नम् इति पद्यते कान्तं क्रियाविशेषणम् इति उक्तं। हम्म। पन्नम् इति क्रियाविशेषणमस्ति वा? पन्नमिति पदम्। हा, परन्तु क्रियाविशेषणम् इति किमर्थम् उक्तं तत्र? नाम क्रियाविशेषणानां परिचयः अस्ति वा भवताम्? क्रियायाः बोधः भवति तस्मिन्। हम्म। नपुंसकलिङ्गे भवति, तत्तु आम्। जानामि। परन्तु तदेव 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 तथैव सम्यक् अवगतम्। यथा देवदत्तः मृदु पचति, तत्र मृदु इति क्रियाविशेषः क्रियाविशेषणमस्ति, भवति। सत्यम्। एवम् आ, अत्रापि पन्नं गच्छति नाम पतनक्रियाविशेषं कृत्वा गच्छति, पतनक्रियां कुर्वन् गच्छति। दूरं गच्छति इत्यस्मिन्नपि क्रियाविशेषणं भवति वा? शक्यते। पारं गच्छति, तेऽपि अध्वानम् अपि तत्र नपुंसकलिङ्गे अस्ति, परन्तु अध्वानं तु न न, ओके, तानि तु नामपद। तानि कर्मपदानि साक्षात्। कर्मपद अस्तु। एतदपि कर्म एव। हा, कर्म भवति किल? पन्नं गच्छति इत्यत्र कर्म एव, परन्तु कृतान्तं यत् पदं वर्तते तत् क्रियाविशेषणम् अस्ति। पृथक्तया किमर्थम् उक्तम् इति एव मया न अवगम्यते। अस्तु, तान्तमस्ति तत् तत्र क्रियाविशे शब्दस्य सूक्ष्मतया परिचयाय पन्नम् इति किम् तदर्थम्। इदानीं पतितम् इत्यत्र कृतप्रत्ययः भावार्थे अस्ति। पतितमिति पन्नं गच्छति इति, पन्नं पतितं गच्छति इत्युक्तं खलु, नाम पन्नमिति शब्दस्य अस्तु अस्तु, अवगतम्। पर्यायशब्दः परियुक्तः पतितम् इति। हम्म, हम्म। एवं पदशब्दादपि क्तप्रत्ययः भावार्थे अस्ति। भावः नाम क्रिया। अतः निष्पन्नं यत् एतत् पदम् अस्ति, पन्नं वा पतितं वा इति पतनक्रियायाः विशेषणभूतं पदं भवति इति भावः इति स्पष्टतार्थम् उक्तमस्ति। सम्यक्तया पन्नम् एतस्य अर्थं भवन्तः जानीयुः इति स्पष्टताकरणाय एवम् उक्तवान् ग्रन्थकारः। अस्तु अस्तु महोदय। तथास्तु। अग्रिमं वार्तिकं पठामः खलु। उरसोलोपश्च इति अस्ति। अस्य कः अर्थः? नाम उर्स् इति अपि एकम् उपपदं स्वीकरणीयम्। तस्मिन् उपपदे गम् धातोः डप् प्रत्ययः वक्तव्यः, परन्तु एकं कार्यम् इतोपि करणीयम्। उरस् इत्यस्य सकारस्य लोपः अपि करणीयः इति वः। ततः आम्, स च अलोन्त्यस्य इति परिभाषया उरस् इत्यत्र विद्यमानस्य अन्त्यस्य सकारस्य लोपः भवति। उरः उरसि उरांसि एवं मनस शब्दवत् रूपाणि भवन्ति। उरः नाम वक्षः, वक्षो भागः। तर्हि उरसा गच्छति इति उरगः इति साध्यते। वक्षसा गच्छति, सर्पः तथैव करोति खलु न? वक्षसा, तस्य वक्षो भागः यः अस्ति तस्य वक्षसः प्रयोगं कृत्वा गच्छति। तर्हि उरस गम् ड सकारस्य लोपः भवति। उर गम् ड टेः लोपः उर ग उरग उरगः इति रूपं सिद्धं भवति। अत्र केन सूत्रेण सकारस्य लोपः भवति महोदय? अनेन वार्तिकेन एव, अत्र पश्यन्तु, उरसो लोपश्च इति।
नाम उर्स् इत्यस्य सकारस्य लोपः च भवति। तर्हि अस्तु अस्तु अवगतम्। नाम उर्स् इति उपपदे सति गम् धातोः डप् प्रत्ययः तु भवत्येव, परन्तु उरस् इत्यस्य सकारस्य लोपः च भवति। एतत् कार्यद्वयम् एतेन वार्तिकेन क्रियते, डप् प्रत्ययविधानम् अपि च उरस् इत्यस्य सकारस्य लोपः इति। अतः उरगः इति रूपं सिद्धं भवति। अत्रापि पूर्वदेव विवेकः करणीयः। नाम सर्पार्थे संज्ञा अस्ति चेत् सः शब्दः अपि अत्र व्युत्पादितः भवति, परन्तु सर्पः एव अर्थः भवति इति न। यः कोऽपि सैनिकः वा अथवा यः कोऽपि शिशुः वा यः चलितुं समर्थः नास्ति, यः उरसः भागमादाय चलति, सः उरगः भवति इति। समीचीनम्। एवमस्ति अत्र विशेषः। अग्रिमं वार्तिकं पश्यामः। अग्रिमकक्षायां पश्यामः महोदय। तथा वा? अस्तु तर्हि। अत्र त्रयः वार्तिकानि सन्ति इतोपि आं त्रीणि त्रीणि। वार्तिकानि त्रीणि सन्ति। आं सन्ति सन्ति। अस्तु अस्तु। अग्रे पश्यामः। तत् न अस्तु समाप्यते यतोहि त्रीणि वार्तिकानि सन्ति। अस्तु महोदय, अवश्यं यथा भवन्तः वदन्ति। अद्यतनपाठमादाय कोऽपि प्रश्नः यदि पृच्छन्तु कृपया, अन्यथा वयं मङ्गलाचरणं कुर्मः। अस्तु। ॐ विश्वानि देव सवितर्दुरितानि परासु वा, यद्भद्रं तन्न आसु वा, श्रौत्रार्हन्ति चणैर्मुम्नैर्महर्षिभिरहर्दिवन्तोऽष्टूयमानोऽप्यगुणो विभुर्विजयते तराम्। पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः पाणिनिकात्यायन पतञ्जलिभ्यः शक्तिविद्यासम्प्रदायकर्तृभ्यो नमः ऋषिभ्यो मुनिभ्यो गुरुभ्यश्च नमो नमः। एवञ्च वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य अस्माकं क्रमे पूर्वकृदन्तप्रकरणस्य एषः 50 पाठः अथवा 50तमः पाठः सम्पन्नतां गतः। अग्रिमपाठे अग्रिमं विषयमादाय पुनः उपस्थिताः भविष्यामः। तावता नमः सर्वेभ्यः भवद्भ्यः श्रोतृभ्यः।